ఓం శ్రీ గణాధిపతి అనమ్మ శ్రీగురుపూనమ్మ శ్రీ చంద్రశేఖర అష్టకం ఈ చంద్రశేఖర అష్టకాన్ని ప్రతిరోజు కానీ ప్రతి సోమవారం కానీ శ్రద్ధాభక్తులతో విన్నా చదివినా వారికి మృత్యు భయం ఉండదు మంచి ఆయురారోగ్యాలు సంపదలు సిద్ధిస్తాయని పెద్దలు చెప్తారు మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను వాటిని విని భగవంతుని కృపకు పాత్రలు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ శ్రీచంద్రశేఖరాష్టకం చంద్రశేఖర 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 పాహి చంద్రశేఖర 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 రక్షమా न सानुशरासनं रजता त्रिशृङ्गनिकेतनं सिञ्जनीकृतपन्नगेश्वरमच्युतानलसायकं क्षिप्रदग्धपुरत्रयं हृदशालयैरभिवन्दितं चन्द्रशेखरमास्त्रे मम किं करिष्यति पञ्चपादपुष्पगन्धिपदाम्बुजद्वयशोभितं काललोचनजातपावकदग्धमन्मदविग्रहं भस्मदिग्धकलेभरं भवनाशनं भवमव्ययम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः चर्म कुत्रोत्तरीयमनोहरं पङ्कजासन्नपद्मलोचनपूजिताङ्घ्रिसरोरुहं देवसिन्धुतरङ्गसीकरसिक्तशुभ्रजटाधरं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यक्षराजसखं भगाक्षहरं भुजङ्गविभूषणं शैलराजसुता परिष्कृतचारुवामकळेवरं पेळनीलगळम् परश्वधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः कुण्डलीकृतकुण्डली भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं समनान्तकं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भेषजम्भवरोगिणामखिलापदामपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं मुक्तिफलप्रदं सकलाघसङ्गनिबर्हणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरम् सर्वभूतपतिं परात् परमप्रमेयमनुत्तमं सोमवारिणभूताश न सोमपानिलकाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै विश्वसृष्टिविधायिनं पुनरेव पालन तत् परं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनाथयुधसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै मृत्युभीतमृकण्डसूनुकृतस्तवं शिवसन्निधौ कुत्र च यः पटेन हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरं चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः इति श्रीचन्द्रशेखराष्टकं कर। यदक्षरपदभ्रष्टं मात्रा हीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवा शङ्करा नमोऽस्तु ते सर्वं श्रीषिवार्पणमस्ति